ओम श्री परमात्मने नमः। अथ श्रीमद्वाल्मीकीये बालकाण्डे तृतीयः सर्गः। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं व्यक्तमन्वेषते भूयो यद्वृत्तं तस्य धीमतः। उपस्पृश्योदकं सम्यङ् मुनिस्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम्। रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण सराष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः। हसितं भाषितं चैव गतिर्यावच्च चेष्टितं तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति। स्त्रीतृतीयेन च तथा यत्प्राप्तं चरतावने सत्यसन्धेन रामेण तत्सर्वं चान्ववैक्षत। ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः। पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण स महामतिः। अभिरामस्य रामस्य तत्सर्वं कर्तुमुद्यतः। कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरम् समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरम्। स यथा कथितं पूर्वं नारदेन महात्मना रघुवंशस्य चरितं चकार भगवान् मुनिः। जन्म रामस्य सुमहद्वीर्यं सर्वानुकूलताम् लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलताम्। नानाचित्राः कथाश्चान्या विश्वामित्रसहायने जानक्याश्च विवाहं च धनुषश्च विभेदनम्। राम राम विवादं च गुणान् दाशरथेस्तथा तथाभिषेकं रामस्य कैकेय्या दुष्टभावताम्। विघातं चाभिषेकस्य रामस्य च विवासनम् राज्ञः शोकं विलापं च परलोकस्य चाश्रयम्। प्रकृतीनां विषादं च प्रकृतीनां विसर्जनम् निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनम् भरद्वाजाभ्यनुज्ञानाच्चित्रकूटस्य दर्शनम् वास्तुकर्मनिवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियाम्। पादुकाग्र्याभिषेकं च नन्दिग्रामनिवासनम् दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासमाख्याञ्च अङ्गरागस्य चार्पणम् दर्शनं चाप्यगस्त्यस्य धनुषो ग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोरुत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणम् कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनम् शबरीदर्शनं चैव फलमूलाशनं तथा प्रलापं चैव पम्पायां हनूमद्दर्शनं तथा ऋष्यमूकस्य गमनं सुग्रीवेण समागमम् प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहम् वालिप्रमथनं चैव सुग्रीवप्रतिपादनम् ताराविलापं समयं वर्षरात्रनिवासनम् कोपं राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनम् प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनम् पर्वतारोहणं चैव सागरस्यापि लङ्घनम् समुद्रवचनाच्चैव मैनाकस्य च दर्शनम् राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनम् सिंहिकायाश्च निधनं लङ्कामलयदर्शनम् रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् आपानभूमिगमनमवरोधस्य दर्शनम् दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम्। अशोकवनिकायानम् सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानम् च सीतायाश्चापि भाषणम् राक्षसीतर्जनम् चैव त्रिजटा स्वप्नदर्शनम् मणिप्रदानम् सीताया वृक्षभङ्गम् तथैव च राक्षसी विद्रवम् चैव किङ्कराणाम् निबर्हणम् ग्रहणम् वायुसूनोश्च लङ्कादाहाभिगर्जनम् प्रतिप्लवनमेवाथ मधूनाम् हरणम् तथा राघवाश्वासनम् चैव मणिनिर्यातनम् तथा सङ्गमम् च समुद्रेण नलसेतोश्च बन्धनम् प्रतारम् च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गम् वधोपायनिवेदनम् कुम्भकर्णस्य निधनम् मेघनादनिबर्हणम् रावणस्य विनाशम् च सीतावाप्तिमरेः पुरे विभीषणाभिषेकम् च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनम् भरद्वाजसमागमम् प्रेषणम् वायुपुत्रस्य भरतेन समागमम् रामाभिषेकाभ्युदयम् सर्वसैन्यविसर्जनम् स्वराष्ट्ररञ्जनम् चैव वैदेह्याश्च विसर्जनम् अनागतम् च यत्किञ्चिद् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे तृतीयः सर्गः। श्रीसीतारामचन्द्रार्पणमस्तु।